जैत्यं त्यम आधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मे भश्च मे देवा च मे महिमा च मे परिमा च मे प्रतिमा च मे भस्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे पशश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुभदं च मरुद्धं च मरुद्धिश्च मे कृप्तं च मे कृप्तिश्च मे मभिश्च मे सुमभिश्च मे संज मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यम्पा च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे